अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपया विष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवान् उवाच कुतस्त्वा कष्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्क्वर्यम् अकीर्तिकरमर्जुन क्लैव्यं मास्मगमपार्थ नैतत्वयुपपद्ये क्षुद्रं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठपरन्तप। अर्जुन उवाच कदम भीष्महम संके द्रोणम च मधुसूदन इषुभि प्रतियोत्स्यामी पूजार्हावरी सूदन। गुरून हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्मपीह लोके अत्वार्थकामांसु गुरूणि हैवा भुञ्जीय भोगान् रुदिर प्रदिग्धान् चैतद्विद्मा कतरन्नो गरीयः यद्वा जयेम यदिवानो जयेयुः। यानेव हत्वानाञ्जिदीविषा महास्तेव स्थिता प्रमुखेदार्थराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहितन्मे शिष्यस्तेऽहं शालिमां त्वां प्रपन्नम् नहि प्रपश्यामि ममापनुद्यादि यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषी केशं गुडाकेश परन्तपा नयोत्स्य इति गोविन्दं उक्त्वा तुष्णीं बभूवः। तमुवाच ऋषी केशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवान् उवाच अशोच्य नन्वशोचस्त्वं प्रज्ञवादांश भाससे गतासु न गतासूंशा नानुशोचन्ति पण्डिताः नत्वैवाहं जातु नासं नत्वं नेमे जनाधिपाः न चैव न भविष्यामा सर्वे वयमतःपरं देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः रियस्तत्र न मुह्यते। मातस्पर्शास्तु कौन्तेया शीतोष्णासुखदुःखः दुःखदाः आगमापाहिनो नित्याः स्थांसी तिक्षस्व भारता। यम्मिना व्यतयन्ति ते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोम्रतत्वाय कल्पते नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः स्मनीयोस्तत्त्वदर्शिभिः अविनाशितु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्तहि मे देह नित्यस्योक्ता शरीरिणः अनाशिनो नोप्रमेयस्य तस्मादुद्यस भारत। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् ओदा उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भवितवानुभूयः अजो नित्यशाश्वतो यं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजमव्ययं कथं सा पुरुषः पार्थाकं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि वियाय जिन्नानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्तापः न शोषयति मारुतः अच्छेद्योयमदा योऽयम् अक्लेद्यो शोष एव च नित्यः सर्वतस्थानुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अदच्चैनं नित्यजातं नित्यं वा मन्यसे पृथं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्या हि ध्रुवो मृत्युः ध्रुवं जन्मामृतस्य च तस्मादापर्यारेर्ते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदीर्णम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवश्चैनं मन्यशृणोति श्रुत्वापीनं वेद न चैव कश्चित् देहे नित्यमद्योऽयं देहे सर्वस्य भारता तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मामपि मपि चावीक्ष्य न विकम्पितुमर्हसि धर्म्यादि युद्धश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपर्णं स्वर्गद्वारामपावृतम् सुखिना क्षत्रिया पार्था लभन्ते युद्धमीदृशम् अत चेत्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कत इष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते।
भयादनादपनतम् मनस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाचा वाधांश बहुनः वदिष्यन्ति तवाहिताः निन्नन्तस्तव सामर्थ्यं ततो दुःखतुरं नु किम् अतो वा प्राप्सि स्वर्गं जित्वा वा भोक्षसि महीम् तस्मादुत्तिष्ठ कौन्तेया युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्वां शृणो बुद्ध्ययुक्तो यया पार्था कर्ममन्दं प्रहाप्स्यसि नेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य द्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह गुरुनन्दना बहुशाकायनन्ताश्रा बुद्धयाव्या वसाहिनां यामी मां पुष्टितां वाचं प्रवदन्त्य विपश्चितः वेदवादारता पार्था न्यान्यादस्तीति वादिनः कामात्माना स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यागतिं प्रति गुभोगैश्वर्या प्रसक्तानां तया कृतचेतसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्योभवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्था उदपाने सर्वथा संप्रतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानितः कर्मण्येवाधिकारस्ते माफलेषु कदाचन मा कर्मफला हेतुर्भूः मा ते सङ्गोऽस्तु कर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्ध्योर्समो भूत्वा समत्वं योग उच्यते दूरेण अयवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्छा कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिच्यति तदा गन्तासि निर्वेदं श्रोतवस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदास्तास्यति निश्चला समाधावचला बुद्धिः सदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशवा स्थितति किं प्रभाषेत किमासीत व्रजेतकम् श्रीभगवानुवाच प्रजाहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मनेवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु नोद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितदीर्मुनिरुच्यते यः सर्वत्र नभिः स्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दत्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संवरते चायं कूर्मोऽङ्गाणीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततोऽयपि कौन्तेया पुरुषस्य विपश्चितः इन्द्रियाणि प्रमान्तीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे ईयसीन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठता ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधाद्भवति सम्मोहः सम्मोहास्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषोभित्तैस्तु विषयानीन्द्रियैश्चरन् आत्मवशैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानाम् आनिरस्योपजायते प्रसन्ना चेतसो यासु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चा भाव्यता शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चलतां यन्मनोनु विधीयते तदस्य हरति प्रज्ञां वायोर्नावमिवाम्बसि तस्माद् यस्या महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानिशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृतिभूतानि सा निशा पत्श्वतो मुनेः आपूर्यमाणामचलप्रतिष्ठं समुद्रमापा प्रविशन्ति यद्वत् तत्त्वत्कामायं प्रविशन्ति सर्वे
सशान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमान् चरति निःस्पृहः निर्ममो निरहंकारः सशान्तिमदि गच्छति एषा ब्राह्मी स्थिति पार्था नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति।